महेन्द्रवने उत्तरादिमठः वर्तते। तत्र उत्तरादिमठाधीशाः श्रीसत्यसन्धतीर्थाः यदा दिग्विजयार्थं गोदावरीप्रान्ते ते सञ्चारम् अकुर्वन् तदा तेषां स्वप्नः अभूत्, अहम् अत्र अस्मि, प्रतिष्ठापय इति। साक्षात् भगवान् लक्ष्मीनरसिंहः स्वप्ने आगत्य गुरून् आदिशत्। तथा श्रीसत्यसन्धतीर्थाः यदा अत्रत्यः चाळुक्याः इति तेषां प्रसिद्धराजवंशीयाः आसन्। तादृशसन्दर्भे राजराजनरेन्द्रस्य आस्थाने तेषां आस्थाने एव अस्य लक्ष्मीनरसिंहस्य देवालयः आसीत्। तदा 300 वर्षपर्यन्तं ते लक्ष्मीनरसिंहं ते आराधितवन्तः। अनन्तरं यदा महम्मदीयानां युद्धः अभूत् तदा सर्वे अर्चकाः मिलित्वा देवालयं भगवन्तं वयं तस्य संरक्षणं कुर्मः इति आलोच्य भूमौ स्थाप्य सर्वं तत्र रक्षितवन्तः। तदा यदा 300 वर्षादनन्तरं सत्यसन्धतीर्थाः अत्र आगमिष्यन् तदा लक्ष्मीनरसिंहस्य स्थापनम् अत्रैव मठे अकुर्वन्। ततः पूर्वमेव अस्माकं मठाधिपाः श्रीसत्याभिनवतीर्थानां शिष्याः श्रीसत्याधीशतीर्थाः अत्रैव दिग्विजयं कुर्वन् पूर्वगोदावरीतीरं नाम राजमहेन्द्रवरमागत्य अत्रैव ते सिद्धिं गताः। तेषां वृन्दावनमपि वर्तते सत्याधीशतीर्थाः इति। तेषां चर्मश्लोकः एवं वर्तते। सत्याभिनवजो वेदवेत्ता गुरुवर्पिता किलः सत्याधीशो अवतमान् निर्जिता शेषमायतते। ते वेदे वेदान्ते न्यायव्याकरणेषु तेषां महत्पाण्डित्यमासीत् इति इतिहासतः वयं शृण्मः। तदनन्तरम् अत्रैव अस्मिन्नेव मठे श्रीसत्यज्ञानतीर्थाः सत्यध्यानतीर्थानां गुरुचरणाः सत्यज्ञानतीर्थाः ते अत्रैव आगत्य तेपि तेषां वृन्दावनमपि अस्मिन्नेव मठे वर्तते। तेषां चरित्रं बहु वर्तते। यदा ते स्वामिपादाः तिरुमला गत्वा श्रीनिवासस्य दर्शनार्थं गताः, तस्मिन् दिवसे अभिषेकः आसीत् भृगुवासरे। अनन्तरं स्वामिपादाः तत्रैव भगवतः स्तुतिं कुर्वन् ते तत्रैव स्थिताः। यदा अभिषेकानन्तरं सर्वे अर्चकाः भगवतः अलङ्कारं कर्तुम् उद्युक्ताः तदा कस्तूरीतिलकं भगवतः ललाटे स्थापनीयः। परन्तु एकवारं द्विवारं यदा ते स्थापितवन्तः तत् पुनः पतति। अस्माकं कश्चन दोषः यदि भवेत् तदा भगवान् न स्वीकरोति इति ते सञ्चिन्त्य बहिः केऽपि भक्ताः वर्तन्ते वा तदा दृश्यतामिति तेषां मध्ये प्रधानार्चकः तत्र आगत्य स्वामिपादान् यदा दृष्टवान् तदा स्वामिपादान् अन्तः एव स्वीकृत्य अन्तः एव तेषां गमनमभूत्। तदा ते तत्रैव स्थित्वा भगवतः श्रीनिवासस्य स्तुतिम् अकुर्वन्। तदा श्रीनिवासः कस्तूरीतिलकं स्वललाटे धृतवान् इति इदम् एकम्। अनन्तरं स्वामिपादाः यदा रजतपीठपुरं गताः तदा स्वामिपादानाम् आमन्त्रणं नासीत्। अतः स्वामिपादाः मठे एव अस्माकं तत्रैव उत्तरादिमठः वर्तते, तत्र मठे एव ते स्थित्वा तत्रैव सुधा अवलोकनादिकं कुर्वन् आसन्। यदा रथः उत्तरादिमठस्य पुरतः आगतः तदा
तत्रतः अणु अपि पुरतः न गच्छति स्म। यतोहि मम भक्तः अत्रैव वर्तते, तम् अदृष्ट्वा अहं पुरतः नागमिष्यामि इति कृष्णस्य सङ्कल्पः, भगवतः कृष्णस्य सङ्कल्पः एवमासीत्। तदा सर्वे सर्वप्रयत्नान् अकुर्वन्, परन्तु रथः अणु अपि पुरतः न प्रचलिष्यति। यदा सत्यज्ञानतीर्थाः बहिरागत्य श्रीकृष्णस्य आरत्यादिकम् अकुर्वन्, तदा कृष्णः रथे पुनः रथोत्सवः अभूत् इति। एवं रीत्या तेषां महत् तपः वर्तते। तेषां ज्ञानभक्तिवैराग्यादिकं वर्णितुं कोऽपि न शक्तः इति। तेषां शिष्याः महा आसेतु हिमाचलं गत्वा द्वैतसिद्धान्तस्य प्रतिष्ठापनम् अकुर्वन्। ते ये सत्यध्यानतीर्थाः ते तेषां शिष्याः, एतेषाम् अनन्तरं ते एव मूलमहासंस्थानपीठे ते विराजमानाः आसन्। ते तेषां चर्मश्लोके एवम् अवदन्, सत्यधीरकराब्जोक्तः ज्ञानवैराग्यसागरः सत्यज्ञानाख्यतरणिः स्वान्तध्वान्तं निकृन्ततु इति। एवं रीत्या अत्र मठे नेत्राणि त्रयोपि इति यथा वदन्ति, तथा भगवतः तथा गुरूणां विशेषसन्निधानं वर्तते। अस्माकं मठाधिपाः अधुना विद्यमानाः स्वामिपादाः श्री सत्यात्मतीर्थाः मामत्र अर्चनादिकं सर्वं मठव्यवस्थापनं कर्तुम् आदिशन्। तेषाम् अनुग्रहेण किञ्चित् प्रवर्तते। अधुना मठस्य जीर्णोद्धारः अपि प्रचलन् अस्ति। अधुना सतीशाचार्याः सर्वे आगतवन्तः दर्शनार्थं। ये केऽपि भक्ताः आगमिष्यन्ति चेत् तेषां यथा अस्माकं शक्तिरस्ति तथा वयं व्यवस्थां कुर्मः इति उक्त्वा विरमामि। Ang gusto mo naman yan, tapos sabi ko,